व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। साम्प्रतम् अचः परस्मिन् पूर्वविधौ इति सूत्रस्य व्याख्यानं प्रचलति। अतीतदिने तत्र एकादेशीयस्थानिद्भावस्य स्वरूपं कथं सिद्ध्यति इति विषये तत्र व्याख्यानं जातम्। अनन्तरं तत्र हलचोः आदेशः स्थानिद्भवति न वा इति विषये तत्र विचारः प्राचीचलत्। अद्य तस्मिन्नेव समये तत्र स्थूलादीनां यणादिलोपो वादेशः इति वार्तिकम् उपात्तम् आसीत्, यस्य व्याख्यानं भगवता भाष्यकारेण विहितम्। स्थूलादीनां यणादिलोपे अवादेशो वक्तव्यः स्थवीयान् दवीयान् एवं रूपः तत्र विचारः सञ्जातः आसीत्। तत्र एतस्मिन् प्रसंगे तत्र स्थूल इति शब्दः वर्तते। स्थूल दूर इत्यादि शब्दानां विषये तत्र चिन्तनम् आगतं वर्तते। तत्र विचारः करणीयः कथं स्थवीयान् इति रूपं सिद्ध्यति एतस्मिन् विषये अत्र विचार्यते। तत्र एवम् अस्ति। तत्र एकं सूत्रम् आगतं वर्तते। स्थूल दूर युव ह्रस्व क्षिप्र क्षुद्राणां यणादि परं पूर्वस्य च गुणः। तेन अतिशयः स्थूलः अनयोः अतिशयः स्थूलः इति विग्रहे स्थूल शब्दात् अत्र ईयसुन् प्रत्ययः भवति। अत्र स्थूल दूर इत्यादि सूत्रेण तत्र अन्त्यस्य लोपः अथ च गुणः भवति। अन्तः यण् अत्र वर्तते। स्थूल इत्यत्र ल इति तस्य लोपः भवति। तत्र स्थू घटकः यः उकारः तस्य गुणः भवति। तेन स्थो ईयस् इति जायते। अनन्तरं तत्र अवादेशे सति स्थवीयस् इति भवति। स्वादिकारे कृते सति स्थवीयान् इति भवति। एवमेव अनयोः अतिशयः दूरः इति विग्रहे अत्र दूर शब्दात् येषुन् प्रत्ययः रेफस्य लोपः अनेनैव सूत्रेण गुणः तेन दवीयस् इति भवति। स्वादिकारे दवीयान् इति भवति। तो अत्र यणः लोपः भवति, रेफस्यापि लोपः वर्तते। तो गुणलोपयोः अत्र एक कालावच्छेदन स्थितिः जायते। अर्थात् एकस्मिन्नेव काले तत्र गुणः अपि भवति यणः लोपो अपि भवति। तो अत्र कस्य तत्र स्थाने भावेन कार्यं स्यात् इति विचारे अत्र उच्यते।
स्थानिनः अनादिष्टात् च पूर्वत्वात् तद्वारेण गुणस्यापि भविष्यति। यतो हि अत्र स्थानीयः वर्तते लकारः स्थूल इत्यत्र दवीयान् इत्यत्र रेफः सः अनादिष्टात् तत्र वर्तते अचः अतः तस्य तत्र स्थानिनः अनिदिष्टात् अचः पूर्वत्वात् तद्वारेण गुणस्यापि तत्र ग्रहणं भवति। अनया रीत्या अत्र तत्र स्थानिभावः भवितुम् अर्हति। तो अत्र स्थूलादिगणादिलोपः अवादेशः वक्तव्यः। यतो हि अत्र यणादेशः अवादेशः न स्यात्। कथं? तत्र स्थानिद्भावस्य सत्त्वात्। एवं रूपेण अत्र विचारः दत्तः आसीत्। एवं केकय मित्रयो रियादेशः एत्वम् इत्यत्र विचारः तस्मिन् दिने सञ्जातः। केकय शब्दः मित्रयु शब्दः। तो मित्रयु शब्दः यः वर्तते तस्य अत्र दाण्डिनायन इत्यादि सूत्रेण अत्र यु इति शब्दस्य लोपः भवति। तेन मित्र इति शब्दः जायते। तत्र केकय शब्दात् तत्र मित्र शब्दात् यु लोपे सति तत्र ढग प्रत्यये सति केकय इत्यत्रापि तत्र यकारस्य लोपे कृते सति कैकेयः मैत्रेयः एवं रूपेण तत्र प्रयोगः सिद्ध्यति। तो अत्रापि चेत् अत्रापि अचि इति एत्वं न सिद्ध्यति। अत्र लिखितं वर्तते। अतः अचि परे अत्र एत्वं न स्यात्। अत्रापि स्थानिद्भावात् तदर्थम् अत्र कश्चन विचारः करणीयः। एवं उत्तरपदलोपे च दोषः भवति। दध्युपसिक्तः सप्तवा इति दधिसप्तवा। अत्र शाक्पार्थिवादी इत्यनेन तत्र उत्तरपदस्य लोपः भवति। पूर्वपदस्य उत्तरपदलोपः तेन दध्युपसिक्ताः सत्त्वा दधिसप्तवा एवं रूपेण भवति। अत्र किं स्यात्? अत्र दधि उपसिक्ताः इति उपसिक्ताः इत्यस्य लोपः वर्तते। तस्य स्थानिद्भावात् अत्र उकारस्य सत्त्वात् अत्र यणादेशः प्राप्नोति। अर्थात् इकोणस्य सूत्रेण यण् स्यात्। यथा दध्युपसिक्तः इत्यत्र यण् वर्तते तथा अत्र यण् स्यात् अचि इति तस्य स्थानिद्भावेन तत्र आदाय। एवं रूपेण अत्र विचारः वर्तते। अत्र समानाधिकरणाधिकारे तः तृतीय पूर्वपदे उत्तरपदलोपश्चत्र वर्तते। यङ् लोपे यणि यण इयङ् उङवः। यङ् लोपे कृते सति यण् न स्यात् इयङ् न स्यात् उबङ् न स्यात्। तत्र प्रयोगाः सन्ति। यङ् लोपे यण् इवङो न सिद्ध्यन्ति। चेच्यः नेन्यः चेक्ष्यः चेक्रियः लोलुवः पोपुवः। अत्र किमस्ति? चेचेति इति चेच्यः नेनेति इति नेन्यः क्षेति इति चेक्ष्यः चेक्रेति इति चेक्रियः लोलोति इति लोलुवः पोपोति इति पोपुवः। अत्र यङ् लुगन्तस्य एतानि उदाहरणानि सन्ति। अत्र यलुगन्ते तत्र चीचने धातोः चेचेति इति रूपं भवति। नी धातोः तत्र नेनेति इति रूपं भवति। क्षी धातोः तत्र चेक्षेति इति रूपं भवति। क्री धातोः तत्र चेक्रेति इति रूपं भवति। एवं लू धातोः लोलोति पू धातोः पोपोति। अत्र एवं भूते विग्रहे सति अत्र किं भवति? अत्र अच प्रत्ययः भवति। नन्दिगैः प्रचादिभ्यः ल्योनिने च। तो अत्र पचादिगणे तेषां पाठं मत्वा अत्र अच प्रत्ययः भवति। तेन अत्र चेची आ नेनी आ चेक्षी आ चेक्री आ लोलु आ पोपु आ इति भवति। अत्र नेनी आ चेची अ इत्यत्र एर्णकाच संयोग पूर्वस्य इति सूत्रेण अत्र यण् जायते। तेन चेच्यः चेन्नेन्यः इति भवति।
चेक्षी अ चेक्री अ इत्यत्र यतो हि संयोग पूर्वः वर्तते अतः हिरण्यकार संयोग पूर्व तस्य प्रवृत्ति न भवति। फलतः अचिष्णु धातुर्वायोरवौ सिप् सूत्रे अत्र इयं सति चेक्षियः चेक्रियः इति भवति। लोलुवः पोपुवः इत्यत्र लोलु आ पोपु आ इत्यत्र अत्र अपि यण न भवति। कथम् ओसुप् इत्यत्र सुपि इति रूपं तत्र कथनं वर्तते, अर्थात् सुप् परे एव तत्र यण विधीयते। अत्र सुप् नास्ति, अत्र तु कृत् प्रत्ययः वर्तते। तस्मात् हेतोः अत्रापि उवङ् भवति, तेन लोलुवः पोपुवः इति जायते। अत्र किं स्यात्? अत्र यः यङः लोपः वर्तते तस्य चेत् अत्र यह अकारः तो लोपः इति सूत्रेण तस्य लोपः संजातः, तत्र तस्य स्थाने भावः अत्र क्रियते चेत् तर्हि अत्र न तु यण् स्यात् नेन्यः चेन्यः इत्यत्र यण् चेच्यः नेन्यः इत्यत्र यण् न स्यात् चेक्रियः चेक्रियः लोलुवः पोपुवः इयम् एतेषां विधानं न भवितुमर्हेत् व्यवधानस्य सत्त्वात्। फलतः अत्र तादृशः स्थानिद्भावः न करणीयः इति कथ्यते। भाष्यकारः कहते अस्तु तर्हि न स्थानियत्, अर्थात् हलचोः विषये तत्र स्थानिद्भावः न भवेत्। किन्तु अस्थानित्वे यङ् लोपे गुणवृद्धि प्रतिषेधः, किन्तु स्थानिद्भावः न भवति चेत् तर्हि यत्र यङ् लोपः भवति तत्र गुणवृद्धयोः प्रतिषेधः कथनीयः। यथा लोलुवः पोपुवः सरीसृपाः मरीमृजाः, तो लोलुवः पोपुवः अत्र अच् प्रत्ययः, अत्र गुणस्य प्रतिषेधः करणीयः, गुणः न स्यात्। सरीसृपाः इत्यत्रापि गुणस्य प्रतिषेधः करें, मरीमृजाः अत्यत्र मृजेर्वृद्धि तेन वृद्धेः प्रतिषेधः करणीयः। भाष्यकारः कथयति अत्र दोषः नास्ति। कथम्? न धातुलोप आर्धातुक इति सूत्रेण गुणस्य निषेधः स्यात्, परन्तु अत्र दोषः न भवति। एवं रूपेण अयं विषयः समाहितः यत् यः तत्र पूर्वं यः विषयः उपस्थापितः यत् हलचोः आदेशः स्थानिद्भवति न वा भवति इत्यस्मिन् विषये। अधुना अपरः विषयः आयाति स्थान्याश्रयणानाश्रयणम्, अर्थात् किं पुनः आश्रियमाणायां प्रकृतौ स्थानिद्भावः भवति आहोषित अविशेषेण, अर्थात् यत्र कार्यस्थान्याश्रितः किं तत्रैव स्थानिद्भावः भवति अथवा यत्रापि अनाश्रितः तत्रापि स्थानिद्भावः भवति इति विचारः साम्प्रतं जायते। भाष्यकारः कथयति कस्यात्र विशेषः आश्रियमाणां प्रकृतौ स्थानिद्भावः भवतु अथवा सामान्येन आश्रियमाणायाम् अनाश्रियमाणायां प्रकृतौ सर्वत्र स्थानिद्भावः भवतु, अत्र कः विशेषः? भाष्यकारः कथयति विचारयति तत्र पूर्वं तत्र वार्तिककारस्य वार्तिकं वर्तते अविशेषेण अस्थानिवत् इति चेत् लोपयणादेशे गुरुविधिः। अविशेषेण अर्थात् तत्र प्रकृतौ आश्रियमाणायाम् अनाश्रियमाणायां सर्वत्र चेत् तत्र स्थानिद्भावः, तर्हि तत्र लोपयणादेशे यत्र लोपः भवति यणादेशः भवति तत्र गुरुसंज्ञा स्यात्। गुरुसंज्ञायां तत्र अन्ये तत्र गुरुद्देशकानि यानि कार्याणि तानि स्युः। विशेषेण स्थानवति चेत् लोपयणादेशयो गुरुविधिर्न सिद्ध्यति, गुरुविधि न सिद्ध्यति। कथम्? जैसे श्लेष्माघ्नो पित्ताघ्नो दाध्यश्व माध्यश्व, अत्र किमस्ति? श्लेष्माणं हन्ति पित्तं हन्ति इति विग्रहे अत्र क प्रत्ययः भवति। श्लेष्म पूर्वक हन धातोः अत्र क प्रत्ययः भवति। अत्र क प्रत्यय मूलविजादित्वात् इति अनेन वार्तिकेन तत्र क प्रत्यये सति अत्र क प्रत्ययः अत्र उपपन्नत्वेन समासादिकार्ये कृते सति पित्त
श्लेष्म हन अ पित्त हन आ इत्यवस्थायाम् अत्र उपधा लोपे अहोहन्तिरिति सूत्रेण अत्र कुत्वे कुत्वादिकारे कृते सति श्लेष्मघ्न पित्तघ्न इति भवति। तो घ्न इति संयोगे परे अत्र श्लेष्म घटकस्य मकाराकारस्य तत्र गुरु संज्ञा भवति संयोगे गुरु इति सूत्रे। एवं पित्त इत्र तकार घटकस्य अकारस्य अपि तत्र गुरु संज्ञा जायते। तो अत्र किं भवति तर्हि गुरु संज्ञायां जातायां गुरु रणितोऽनन्तापेकस्य प्राचाम् इति सूत्रेण अत्र प्लुत कार्यं जायते। श्लेष्माघ्न पित्ताघ्न इति भवति। एवमेव दाधि अश्व माधि अश्व इत्यवस्थायां यदा यण भवति तो दाध्यश्व माध्यश्व भवति। अत्रापि किं जायते दध्यश्व दधि अश्व मधु अश्व एवं रूपेण वर्तते। दाधिने दधि अश्व मधु अश्व अत्र यण भवति तर्हि दध्यश्व मध्यश्व इति जायते। अत्र यणः सत्त्वात् अत्रापि संयोग परे दध्यश्व इत्यत्र दकार घटकस्य अकारस्य मध्वश्व इत्यत्र म घटकस्य अकारस्य अत्र संयोगरीत्या गुरु संज्ञा भवति। गुरो णितोऽनन्तापेकस्य प्राचाम् इति प्लुत भावः। अत्र किं स्यात् विशेषेण सद्भावः क्रियते तर्हि अत्रापि हन हनः यः अकारस्य लोपः तस्य स्थाने उद्भावात् संयोगाभावात् तत्र संयोगः न स्यात्। यदि संयोगः न स्यात् तर्हि गुरुसंज्ञा न स्यात्। गुरुसंज्ञा न चेत् भवति चेत् तर्हि अत्र गुरो णितोऽनन्तापेकस्य प्याचाम् इस सूत्रेण प्लुत विधानं न भवति। एवं दध्यश्व मध्यश्व इत्यत्रापि तथैव यणः यः तत्र यणकार्यं जातं तत्र स्थाने भावः क्रियते चेत् तर्हि अत्रापि तत्र प्लुत विधानं न स्यात्। तेन दाध्यश्व माध्वश्व अत्रापि प्लुत कार्यं न भवेत्। एवं रूपेण दोषः भवति। प्रथमः दोषः। अपरश्च दोषः दीयते द्विर्वचनादयश्च प्रतिषेधः। द्विर्वचनादयश्च प्रतिषेधे वक्तव्याः द्विर्वचन वरेय लोप। तो दुर्वचन तो अर्थात न प्रधान द्विर्वचन वरेय लोप स्वस्वरण इत्यादि विषये तत्र दोषः भवति। कः दोषः अत्र स्यात् अत्रापि जो है प्रतिषेधे तत्र स्थानिक भावस्य स्वरूपं स्यात् स्थानिक भावः स्यात् तस्यापि प्रतिषेधः वक्तव्यः। सलोपे लुग वचनम सलोपे लुग वक्तव्यः यथा अदुग्ध अदुग्धाः अदुग्ध अदुग्धाः अत्र लुगवा दुह दीह लुह गुहात्मे पदे दन्ते इति सूत्रम् अत्र वर्तते। तो अत्र क्सा इत्यस्य लोपं विदधाति विकल्पेन। अदुह त इति वर्तते क्सा प्रत्ययः तस्य लोपः भवति। तेन लोपे सति अत्र दुः घटकः यः हकारः तस्य दादेन सति घ भवति। यशोधरते तकारस्य धकारः भवति। जलां जत्स्वे सति अदुग्ध इति भवति। तो अदुग्ध इति प्रथम पुरुषैक वचने लुङ्लकारे अदुग्धः इति तत्र यतो यत्र थास् प्रत्ययः जायते तेन अदुग्धः इति भवति। तो एवं अत्र दोषः। तो कः दोषः स्यात् अत्र अक्षः यः लुक् जायते तत्रापि स्थाने भवति चेत् क्रियते तर्हि अत्र लुक् न स्यात्। तो एवं अर्थमपि स्थाने भावः करणीयः। हन्तेर्घत्वं हन्तेः च घत्वं वक्तव्यं। घ्नन्ति घ्नन्तु अघ्नन् अत्र हन धातु लट्लकारः लट्लकारः प्रथम पुरुष बहुवचने झी प्रत्यय हन झी इति भवति। झकार झकार स्थाने अन्तादेशे हन अन्ति इति जायते। हन अन्ति गमहन इत्यादि सूत्रेण यदा हन घटकस्य उपधाकारस्य लोपः भवति तर्हि न इति भवति न अन्ति इति। हो हन्ते ऋणिन्युस् सूत्रेण घत्वे सति घ्नन्ति इति रूपं जायते। एवमेव तत्र
लोट लकारे प्रथम पुरुष बहुवचने तत्रैव घनन्तु इति एव तत्र हन धातोः लङ् लकारे प्रथम पुरुष बहुवचने एव अघनन इति भवति। तो अत्र सर्वत्र किं भवति हन्तेर् घत्वं वक्तव्येन घत्वं न स्यात्। कथम् अत्रापि उधा लोपः या जायते तस्य स्थानद्भावात् तत्र हो हन्तरेण्यने सूत्रस्य प्रवृत्तिर्न स्यात्। एवम् अत्र दोषः दत्तः। तर्हि किं क्रियते? अस्तु तर्हि आश्रियमाणायां प्रगतौ स्थानभावस्य तदा उच्यते ग्रहणेषु स्थानमिति चेत् जग्ध्यादिष्वादेश प्रतिषेधः इति वार्तिकम्। ग्रहणेषु स्थान अर्थात आश्रियमाणायां प्रकृतौ यदा ग्रहणं भवति ग्रहणस्थाने भवति चेत् जग्ध्यादिषु आदेशस्य प्रतिषेधः वक्तव्यः। यः जग्धादिषु ये आदेशा भवन्ति तेषां प्रतिषेधः वक्तव्यः। यथा निराद्य समाधि निर्पूर्वक अद धातु अत्र वर्तते अक्त्वा प्रत्ययः तस्य स्थाने ल्यप् भवति निराद्य एवं संपूर्वक अद धातुः तस्मात् अक्त्वा प्रत्ययः तस्य ल्यप् भविष्यति समाधि इति भवति। अत्र अदः जग्धिर्ल्यप्ति किति इति जग्धि भावः प्राप्नोति तस्य प्रतिषेधः वक्तव्यः। जग्धि भावः अत्र न स्यात्। तो हि अत्रापि आश्रियमाणायां प्रकृतिः अत्र वर्तते। अत्र अद धातुः अत्र आश्रयणं वर्तते तर्हि अत्रापि जग्धि भावः स्यात् तस्य प्रतिषेधः वक्तव्यः इति एकः दोषः। अपरश्च दीयते यणादेशे यु लोपे त्वानुनासिकात्व प्रतिषेधः। यणादेशे युलोपे युलोप इत्वानुनासिकत्वानां प्रतिषेधो वक्तव्यः। यु इति विषये यु अर्थात तत्र वायव्योः अध्वर्योः नहीं एवं अस्ति तत्र युलोप अर्थात यलोप उलोप एवं रूपं वर्तते। अत्र यलोपः लोपस्य स्थितिर् भवति। लोपरिते यकारस्य लोपः स्यात् लोपो विरुल् तो तत्र यकार वल प्रत्याहारे परे अत्र यकारस्य वकारस्य लोपः भवति। तो वल प्रत्याहारः भवति वकारः वायु इत्यत्र धुर् इत्यत्र और यकारः अत्र तस्य लोपः स्यात्। तो यणः लोपः प्राप्नोति इत्यत्र उलोपः अकुर्वि आशाम् अकुर्व्याशां तो नित्यं करोतेः ये च इति उकारस्य लोपः भवति। अत्र ईत्व एव रूपेण भवति अलुनि आशाम् अलुनस्य ई हल्लघ्योः इत्यत्र ईत्वं प्राप्नोति। अनुनासिकत्वम् अजज्ञि आशाम् अजज्ञासां ये विभाषा इत्यनेन अनुनासिकत्वं प्राप्नोति। एवमेव रायात्व प्रतिषेधस्य वक्तव्यः अर्थात एतेषां प्रतिषेधः करणीयः एतेषां प्राप्तिर्भवति स्थानविद्भावात्। अत्र रै इति शब्दः वर्तते। तर्हि रै इति सप्तमी एकवचने राई इति भवति। तत्र राई आशाम् इति राज्याशाम् तो राज्याशाम् इत्यत्र यदा आयादेशः भवति तदा अत्र रायोहल् इत्यत्र आत्वस्य प्राप्ति भवितुमर्हति तस्य प्रतिषेधः वक्तव्यः। एवं दीर्घे यलोप प्रतिषेधः वक्तव्यः। दीर्घे यलोपस्य प्रतिषेधः शौर्ये नाम हिमवतः श्रृंगे तद्वान् शौर्ये हिमवानिति सौ इन्नाश्रये दीर्घत्वे कृते इति यलोपः प्राप्नोति तस्य प्रतिषेधः वक्तव्यः। किं तात्पर्यम् एतस्य? अत्र शौर्ये नाम हिमवतः श्रृंगे शौर्य नामकः कश्चन हिमवतः श्रृंगः भवति यः श्रृंगं भवति। तो तत्र शौर्यः अस्ति अस्य इति विग्रहे शौर्य शब्दात् अति इनि ठनौ इति सूत्रेण यदा इनि प्रत्ययः भवति तर्हि शौर्य इन भवति। अत्र तु धाय नारायण यस्य यकारस्य लोपे
वर्ण सम्मेलने सौर्यी इति रूपं सौर्यी हिमानी रूपं जाते। अत्र सौ इन्नाश्रये दीर्घत्वे कृते अत्र ई लोपः अत्र भवति। अत्र तो यत् सूत्रं वर्तते सूर्यमत्स्य इति सूत्रेण अत्र ईकारे परे यकारस्य लोपस्य प्राप्तिर्भवति, तस्य प्रतिषेधः वक्तव्यः। अपि च अतो दीर्घे यलोपवचनम्, अतो दीर्घे यलोपः वक्तव्यः गर्गाभ्यां वत्साभ्याम्। अत्र गार्ग्य शब्दः वर्तते, गर्गस्य अपत्यः पुमान् गार्ग्यः एवं वत्सस्य अपत्यः अपत्यं पुमान् वात्स्यः। तो द्विवचने तत्र भ्याम इति विभक्ति आ जाती। तो गार्ग्य भ्याम वात्स्य भ्याम अत्र स्थिति वर्तते। तत्र दीर्घे कृते आपस्तते नाति इति प्रतिषेधः प्राप्नोति। अत्र यकारस्य लोपः न स्यात्, अतः अत्र अनाति इति प्रतिषेधः स्यात्, तस्य प्रतिषेधः वक्तव्यः। भाष्यकारः कथयति यत्र न दोषः नैष दोषः आश्रीयते तत्र प्रकृतिः तद्धिता। यतो हि तत्र तद्धित प्रत्यय स्वीक्रियते, तद्धित प्रत्यय परे एव तत्र लोपः भवति, अन्यत्र न भवति, अतः अत्र लोपः एव न स्यात्। एवं तत्र आशंका तत्र व्यक्ता वर्तते, फलतः अत्र दोषः न भवति। एवं अत्रापि दोषः दत्तः। भाष्यकारः तत्र सर्वान् दोषान् समीक्ष्य वदति, सर्वेषाम् एष परिहारः। तो सर्वेषां कृते एषः परिहारः वर्तते। उक्तं विधिग्रहणस्य प्रयोजनम्, अत्र विधिग्रहणस्य प्रयोजनम् उक्तं वर्तते। विधिमात्रे स्थानिवतः स्यात् इति तत्र कथितं वर्तते। अनाश्रियमाणायां प्रकृतौ इति, अर्थात् विधिमात्रे स्थानिद्भावः भवति, अनाश्रियमाणायां प्रकृतौ स्थानिद्भावः भवति, आश्रियमाणायां प्रकृतौ न भवति। यद्यपि अत्र भाष्यकारः पुनः पृच्छति, भवन्तः यदा इत्थम् उक्तवान् तर्हि ये दोषाः पूर्वं दत्ताः सन्ति तेषां तत्र समाधानं कथं स्यात्, अथवा पुनरस्तु अविशेषण स्थानि वदिति यदि भवान् वक्ति यविशेषेण स्थानिवत् भवतु, तो ननु चोक्तं विशेषण स्थानिवति चेल् लोपयणादेश गुरु विधिर द्विवचनादेश अक्षा लोपे लुक वचनम अंतर्हर्घत्वम एते पूर्वम ये दोषाः दत्ताः सन्ति तेषां समाधानं कथं स्यात् इति प्रश्नः। भाष्यकारः कथयति नैष दोषः यत्तावदुच्यते अविशेषण स्थाने भवति इति चेत् लोपयणादेशे गुरुविधि इति उक्तमेतत् नवा संयोगस्य अपूर्व विधित्वात्। तत्र संयोगः अपूर्व विधि नास्ति, अतः तम आदाय प्रदोषः न दातुं शक्यते। यद्यपि दुर्वचनादेशस्य प्रतिषेधो वक्तव्यः उच्यन्ते न्यास एव, तत्र उच्यन्ते न्यासः एव, न्यास एव उच्यते। कथं न्यासः? तादृशः न्यासः करणीयः, तेन दोषः न भवति। लोपे लुग्वचन विधि क्रियते न्यास, तत्रापि तादृशः न्यासः क्रियते, अर्थात् तेन रूपेण तादृशः व्यवहारः क्रियते। हन्तेरहर्घत्वम् इति विषये भी कथयति सप्तमे परिहारं वक्ष्यति, अर्थात् सप्तमाध्याये एतस्य विषये तत्र समाधानं तत्र कथितं स्यात्। किं समाधानं तत्र वर्तते सप्तमीत्यत्र, अर्थात् श्रुतिकृतम् आनन्तर्यम् आश्रीयते, श्रुतिकृतम् आनन्तर्यम् आश्रीयते, अत्र श्रुतिकृतम् आनन्तर्यम् नास्ति, अतः स्थानिद्भाव भावकृतं यद्व्यवधानं वचन सामर्थ्यात् अत्रापि अविघातकं वर्तते, अर्थात् दोषः नास्ति। तो एवं भूताः अनेके विचाराः तत्र अचः परस्मै पूर्वविधौ इति सूत्र व्याख्याने भगवता भाष्यकारेण अत्र प्रदत्ताः। येषां तत्र विचारः एवं भूताः विचारः प्रायः भगवता भाष्यकारेण सर्वेषु सूत्रेषु क्रियते प्राधान्येन। अत्र स्थाने उदादेशो नलविधौ इति सूत्रेपि भूयान् विचारः सञ्जातः, तथैव अचः परस्मिन् पूर्वविधौ इति सूत्रेपि भूयान् विचारः सञ्जातः। अनयोः सूत्रयोः विषये तत्र सिद्धान्तकौमुद्यां
शेखर ग्रंथे प्रौढ़ मनोरमा ग्रंथे शब्दरत्न ग्रंथे च भूयान विचारः वर्तते तत्र शास्त्रार्थोऽपि भवति तद्रीत्या किन्तु अत्र केवलं भाष्यवचनमेव अस्माभिः उपस्थाप्यते किन्तु यदा आवश्यकं स्यात् तर्हि तेषामपि कथनम् अवश्यमेव स्यात्। तो एवं रूपेण अचः परस्मिन् पूर्वविधेयः सूत्रस्य व्याख्यानं सम्पन्नम्। अधुना न पदान्त दुर्वचन वरे यलोपस्वर सवर्णानुस्वार दीर्घ जश्चर विधिषु एतद् विषये विचारः आयाति। किम एतस्य सूत्रस्य स्वरूपं वर्तते, एतत् सूत्रं किं विदधाति, एतत् सूत्रस्य किं तात्पर्यं वर्तते इति तावद् वयं पूर्वं विचारयामः। अनन्तरम् एतस्य सूत्रस्य विषये भाष्ये यत् प्रतिपादितं वर्तते तस्य व्याख्यानं वयं कुर्मः। एतत् सूत्रं तत्र वस्तुतः तत्र स्थानिद्भावस्य निषेधकं सूत्रं वर्तते। इदं सूत्रं स्थानिद्भावस्य निषेधं विदधाति। एतस्य विषये तत्र सूत्रार्थः वृत्तिरूपः सिद्धान्तकौमुद्यां दत्तं वर्तते। पदस्य चरमावयवो दुर्वचनादौ च कर्तव्ये परनिमित्तोजादेशो न स्थानिवत्। तात्पर्यं किं वर्तते? पदस्य चरमावयवः परमावयवे दुर्वचनादौ च कर्तव्ये पदस्य चरमावयवः अर्थात् अन्त्यावयवः यद् दुर्वचनात् अर्थात दुर्वचन वरे यलोप स्वर सवर्ण अनुस्वार दीर्घ जस् चर विधि अत्र विधि शब्दः वर्तते। तो अत्र पदान्त तो पदान्त इत्यत्र तु भिन्नं वर्तते। दुर्वचनात् दुर्वचनश्च दुर्वचनं च वरे च यलोपश्च स्वरश्च सवर्णश्च अनुस्वारश्च दीर्घश्च जश्च इति तत्र जश्च तत्र पदान्त पदान्तश्चापि तस्य पदान्तस्य दुर्वचन एवं रूपेण द्वन्द्वसमासः इतरेतर द्वन्द्वसमासः एतेषां विधिः येषां विधयः इति पदान्त दुर्वचन वरे यलोप स्वर सवर्ण स्वर दीर्घजश्चर विधयः अत्र चर इत्यपि वर्तते। दीर्घ दीर्घजश्चर दीर्घजश्चरा चरः चर चराम तत्र पदान्त दुर्वचन ये पुनः श्रृण्वन्तु तत्र पदान्तश्च दुर्वचनं च वरे च यलोपश्च स्वरश्च सवर्णश्च अनुस्वारश्च दीर्घश्च जश्च चर्च इति पदान्त दुर्वचन वरे यलोप स्वर सवर्णानुस्वार दीर्घजश्चरः तेषां विधयः इति पदान्त दुर्वचन वरे यलोप स्वर सवर्ण स्वर दीर्घ दीर्घ जश्चर विधयः तेषु पदान्त दुर्वचन वरे यलोप स्वर सवर्ण स्वर दीर्घ जश्चर विधिषु एवं रूपेण अत्र द्वन्द्व समासः वर्तते। द्वन्द्वान्ते च सुरीवाणं पदं प्रत्येकं संबध्यते कृत्वा पदान्त विधि दुर्वचन विधि वरे विधि यलोप विधि स्वर विधि सवर्ण विधि अनुस्वार विधि दीर्घ विधि जस विधि चर विधि एवं एतेषां विषये तत्र परनिमित्तो अजादेशः स्थानिवत् न भवति। एवं भूतं एतत् सूत्रस्य एतेषां समेषां तत्र स्वरूपं वर्तते। अत्र एतेषां तत्र अत्र विधि शब्दः प्रत्येकं मन्यते यथा पूर्वस्मादि। तो पदस्य अत्र पदान्त इस शब्द से अर्थः वर्तते पदस्य अन्तः पदान्तः एवं अत्र वर्तते पदस्य अन्तः अर्थात् चर्मावयः पदान्तस्य विधाने पदान्त कर्म के विधाने पदस्य चर्मावयवे कार्ये दुर्वचनादौ करिष्यति इति यावत् एतस्य अर्थः भवति। तो पदान्तस्य स्थाने विधौ इति एवं रूपेण तत्र व्याख्यानं न भवति। अन्यथा तत्र एषो हन् हसति इति प्रयोगस्य सिद्धिर्न स्यात्। अत्र एवं अत्र विचारः वर्तते एतेषां समेषां तत्र भिन्नं भिन्नं
तत्र स्वरूपं वर्तते समेषां तत्र फलमपि अन्यत् अन्यत् वर्तते। अत्र पदस्य चरमावयव इति प्रथमस्य तावत् उदाहरणं यथा अत्र दत्तं वर्तते। अत्र एषो यन् हसति एवं रूपेण तत्र पदान्तस्य विषये उदाहरणं वर्तते। दुर्वचनस्य उदाहरणं तत्र वर्तते शुद्ध्युपास्यः इति। एवं वरे इत्यस्य यायावरः इति उदाहरणं वर्तते। एवं तत्र लोपस्य उदाहरणम्। अत्र लोपस्य उदाहरणम् अत्र आतो लोप इति च यलोपे तत्र याति इति तत्र वर्तते। एवं रूपेण एतत् उदाहरणं वर्तते। एवं स्वर इत्यस्य उदाहरणं तत्र स्वर इत्यस्यापि उदाहरणं वर्तते चिकीर्षकः इति अत्र वर्तते। एतस्य उदाहरणं स्वर इत्यस्य। सवर्ण इत्यस्य उदाहरणं वर्तते सिंढि इति उदाहरणं वर्तते। एवं अनुस्वारस्य उदाहरणम् अनुस्वारस्य सिंशन्ति इति उदाहरणं वर्तते। कथम् उदाहरणम् इति विषये पश्चात् वदिष्यामि। दीर्घ इत्यस्य उदाहरणं वर्तते। दीर्घस्य उदाहरणं किमस्ति? तत्र तावत् दीर्घस्य उदाहरणं वर्तते। अत्र दीर्घस्य उदाहरणं तत्र दीर्घस्य उदाहरणम् अत्र वर्तते प्रतिदीप्ना इति उदाहरणं दीर्घस्य वर्तते। जस् विधेः उदाहरणं वर्तते सग्धिश्चमे इति उदाहरणं वर्तते। एवं तत्र चर विधेः तत्र जक्षतुः। एवं भूतानि एतानि उदाहरणानि एतस्य सूत्रस्य तानि सन्ति। तानि कथम् उदाहरणानि भवन्ति इत्यस्मिन् विषये पश्चात् वदिष्यामि। अधुना तावत् भाष्ये कः विचारः पूर्वं वर्तते तस्मिन् विषये किञ्चित् चिन्तनीयम्। भाष्यकारः एतस्मिन् विषये वदति पदान्त विधिं प्रति न स्थानिवत् इत्युच्यते तत्र वेतस्वान् इति रुः प्राप्नोति। पदान्त विधिं प्रति स्थान न स्थानवत् इत्युच्यते अर्थात पदान्त विधिं प्रति दुर्वचन विधिं प्रति वरे विधिं प्रति यलोप विधिं प्रति स्वर विधिं प्रति सवर्ण विधिं प्रति अनुस्वार विधिं प्रति दीर्घ विधिं प्रति जस् विधिं प्रति चर विधिं प्रति अस्थानिद्भावः न भवति इति भवतः कथनं वर्तते। तो पदान्त विधि इत्यत्र किं भवति? पदान्त विधिं प्रति स्थाने भवति न भवति इत्युच्यते तर्हि वेतस्य अनुमानितः वेतस् अत्र वेतस् शब्दः वर्तते। तो वेतः शब्दः अत्र वेतः शब्दः कथं? तत्र कुमुद नड वेतसेभ्यो डमत् डमतुप् इति सूत्रेण अत्र डमतुप् प्रत्ययः भवति। अत्र टी लोपः भवति वेतस्य। तो टी लोपे कृते स्वादौ पूर्वं पदम् इति पदसंज्ञायां सकारस्य पदान्तत्वं प्रतिपद्यते। तेन पदान्तस्य विधीयमानत्वात् स्थाने अत्र सकारस्य रुत्वं स्यात् पदसंज्ञायां जातः। तो रुत्वे सति वेतोवान् इति रूपं स्यात् वेतस्वान् स्यात्। अत्र मतुप् इत्यत्र मकारस्य अत्र मतुप् मतः मकारस्य तत्र वकारः भवति। तेन वेतस्वत् इति जायते स्वादिकारे वेतस्वान् इति भवति। अत्र पदसंज्ञायां जातं रुत्वे सति वेतोवान् इति स्यात्। पदान्त विधि प्रति न स्थानिवति यतो हि पदान्त विधि वर्तते स्थानिवस्य निषेधः स्यात् तर्हि एवं स्यात्। यदा निषेधः न भवति तदा अत्र किं वर्तते? अत्र पदसंज्ञायां जातायामपि अत्र स्थानिभावस्य सत्त्वात् अत्र ऋत्वविधिर्न भवति मध्ये व्यवधानात्, किन्तु अत्र व्यवधानं नास्ति अतः अत्र कार्यं भवति। एवं रूपेण कश्चन दोषः अत्र दीयते। तस्य दोषस्य निवारणं कथं स्यात्? भाष्यकारः कथयति दोषः नास्ति यतो हि अत्र पदसंज्ञैव नास्ति। कथम्? अत्र भवसंज्ञा भवति। भासंज्ञा अत्र बाधिका भविष्यति। किं सूत्रं वर्तते भासंज्ञा विधायकं? येन अत्र भवसंज्ञा स्यात् यतो हि अत्र स्वादि कार्यं वर्तते। तेन तत्र अत्र किं भवेत्? अत्र तु
स्वादिश्वरनामस्ति पदसंज्ञा स्यात् तेन वेतस्य सकार घटकस्य सकारस्य तत्र रुत्वं स्यात् अत्र उच्यते तसौ मत्वर्थे। अत्र मत्वर्थे प्रत्यय परे तकारस्य सकारस्य भसंज्ञा अत्र सकारः वर्तते भसंज्ञा भविष्यति तो भसंज्ञा सत्वात् अत्र रुत्वं न स्यात् फलतः अत्र दोषः नास्ति। अकारान्तमेव एतद् भसंज्ञां प्रति पदसंज्ञां प्रति सकारान्तम् अकारान्तम् एतत् भसंज्ञां प्रति तो भसंज्ञा प्रति कथयति अत्र वेतस् इति अकारान्तम् एतद् भसंज्ञां प्रति पदसंज्ञां प्रति सकारान्तं भवति तर्हि यदा पदसंज्ञां प्रति सकारान्तं भवति तदा रुत्वं स्यात् इति कश्चन तत्र आक्षिपति। अत्र कश्चन एकदेशी समादात् ददाति तत्र ननु चैवं विज्ञायते यः सम्प्रति पदान्ते यः सम्प्रति पदान्ते भवति तस्य तत्र रुत्वं स्यात् नहीं सम्प्रति यत् पदान्ते भवति तस्य स्थाने भावस्य निषेधः भवति यः सम्प्रति पदान्तः नास्ति तत्र न भवति। पुनः अत्र उच्यते अत्र कर्म साधनस्य विधि शब्दस्य उपादाने एतदेवं स्यात् अर्थात् अत्र विधि शब्दः वर्तते तो विधि शब्दः विधीयते यः सः विधिः एवं रूपेण यदा कर्मणि की प्रत्ययः भवति विपूर्व धातु क्या तस्य कर्म साधनस्य विधि शब्दस्य उपादाने एतदेवं स्यात् इत्यस्य किं तात्पर्यम् अर्थात उक्त दोषः अत्र न स्यात् और भाव साधने तो सह दोषः भवति अर्थात भावे अत्र क्रियते तदा दोषः। अयं च विधि शब्दः अस्त्येव कर्म साधनं विधीयते यः सः विधि एवं रूपेण अत्र कर्म साधन अर्थात कर्मणि प्रत्ययः वर्तते। भाष्यकारः पुनः अपि अग्रे विचारयति अस्ति च भाव साधनः विधानं विधि इति अर्थात यथा अचः परस्मिन् पूर्वविधौ इति सूत्रे अत्र विधि शब्दः भाव साधनः एव स्वीकृतः तथैव अत्रापि यः विधि शब्दः सोऽपि भाव साधन अर्थात भावे एव तत्र की प्रत्ययान्तः वर्तते फलतः अत्र तदा दोषः न भवति तत्र भाव साधनस्य विधि शब्दस्य उपादाने एष दोषः भवति। ये च ब्रह्मबन्ध्वै अत्र धकारस्य जस्त्वं प्राप्नोति अयमपि दोषः अत्र दत्तः वर्तते। अस्ति पुनः किंचित् भाव साधन विधि शब्दस्य उपादाने सति इष्टं संगृहीतम् आवश्यित दोषान्तमेव अत्र विचारः संजातः यतोहि अयं विचारः भूयान् वर्तते एतस्य समाधाने तत्र समयः अपेक्षते इति लम्बायमानः विचारः अयं वर्तते अतः अद्य अत्रैव विरम्यते पुनः तत्र श्वः एतस्य विषये सम्यक् व्याख्यानं भविता अस्तु सर्वेभ्यो नमः जयतु भारतं जयतु